रूपाय शिवाय ब्रह्मतेजसे कविष्णुहररूपाय नमः श्रीगुरुमूर्तये अज्ञानध्वान्तपटल विध्वंसन दिवाकरान् सच्चिदानन्दबोधैक सुधाम्बुधिकलानिधीन् आदिव्याधिभयग्रस्त प्रपन्नजनरक्षकान् वन्दे बद्धाञ्जलिः श्रीमत्परिज्ञानाश्रमान् गुरून् इलापातालनाकस्त पूजितः श्रीशिवेशितुः चरणाम्बुरहन्यस्त मनोवाक्काय सम्भ्रमान् ईश्वरान् वेदाङ्ग वेदान्तज्ञानिनाम् धुरि छात्रवृन्दसुखाधारान् भजे श्रीशङ्कराश्रमान् उपमाभावमहिमाजित सर्वारिमण्डलान् सारस्वतद्विजवरैराराधितपदाम्बुजान् ऊर्जस्वरान् महामोहग्राहग्रासैककर्मणि नमाम्यानन्दरूपान् श्रीपरिज्ञानाश्रमान् गुरून् एकस्मिन्नद्वितीये च ब्रह्मण्याविष्टमानसान् यमादियोगसम्पत्ति भ्राजमान् मुनीश्वरान् ऐश्वर्यादखिलार्थानाम् दायकान् करुणानिधीन् ईडे योगाम्बुधिक्रीडासक्तान् श्रीशङ्कराश्रमान् ओजस्विनः सुतपसा द्वैताभिवडवानलान् स्वाङ्ग्यब्जशरणोद्धर्तॄन् सौमी श्रीकेशवाश्रमान् औपाधिके कर्मकर्ते मोहितभ्रान्तचेतसाम् समुद्धरणधौरेयान् वन्दे श्रीवामनाश्रमान् अञ्जसा तमसः पारमहायासेन सर्वदा नृपशुन्नयतो नौमि कृष्णाश्रमयतीश्वरान् अहम् वन्दे मनोवाक्याम् पाण्डुरङ्गाश्रमान् मुहुः संसवै पर्या भक्त्या विविधैर्भक्तिलक्षणैः करकञ्ज भवांस्तेषाम् वन्दे धर्मधुरन्धरान् आनन्दरूपिणः श्रीमदानन्दाश्रमसद्गुरून् ब्रह्माविष्करदयान् द्वैतध्वान्तदिवाकरान् प्रशान्तकान्तोपरतान् परिज्ञानाश्रमान् नुमः गरिमा दृश्यते येषाम् वेदान्तार्थनिरूपणे संविज्ञानतपोदीप्तान् निगमागमपारगान् संविद्येवी समासक्तान् श्रुत्यन्तपटदर्शकान् सद्यो जातान् नमाम्यत्र शङ्कराश्रमदेशिकान् भोगराः स्वामिपराः